श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिः अनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकम् वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि सङ्गृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नाम् उपदिशत्पुरा। श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं
रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गं अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिः अनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययः प्रभुः
पूसदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि सङ्गृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नाम् उपदिशत्पुरा। श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः
गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिः अनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि सङ्गृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नाम् उपदिशत्पुरा श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं
तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिः अनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि
तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकम् वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि सङ्गृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नाम् उपदिशत्पुरा। श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो
गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिः अनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि सङ्गृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नाम् उपदिशत्पुरा। श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं
तत्प्रणमामि सदा शिवलिङ्गं। लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिः अनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि सङ्गृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नाम् उपदिशत्पुरा। श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं
जन्मज दुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गं अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिः अनेकात्मा सात्विकः शुद्धविग्रहः
शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकम् वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि सङ्गृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नाम् उपदिशत्पुरा। श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। श्री शिव अष्टोत्तर शतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः
भवः सर्वस्त्रिलोकेशः सितिकण्ठः शिवप्रियः उग्रः कपाली कामारिः अन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमयः त्रयीमूर्तिः अनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरिशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेनो जनकश्चारुविक्रमः रुद्रो भूतपतिः स्थाणुः अहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिः अनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुः अजः पाशविमोचकः मृडः पशुपतिर्देवो महादेवो व्ययः प्रभुः पूषदन्तभिदव्यग्रो दक्षाध्वरहरोहरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोनन्तस्तारकः परमेश्वरः इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकं वेदेषु शिवनामानि श्रेष्ठान्यघहराणि च सन्त्यन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि सङ्गृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नाम् उपदिशत्पुरा। श्रीलिङ्गाष्टकम् ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहं करुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं सर्वसुगन्धिसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं
तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परात्परं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते।